हरिः ओम बृहस्पते आदियादरजो अरेहाद्यो मदविवादिकरादो मज्जनेको जद्दीदायच्छावसरे तपरजात तदस्वा शुद्रविणन्धेहि चित्रम् शान्तं शाश्वतमप्रमेयमनघं निर्वाणशान्तिप्रदं ब्रह्मा शम्भुमणीन्द्रसेव्यमनिशं वेदान्तवेद्यं विभुं रामाख्यं जगदीश्वरं सुरगुरुं मायामनुष्यं हरिं वन्देऽहं करुणाकरं रघुवरं भूपालचूडामणिं गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। सायं पूजा परिपूर्णार्थे विलेपनार्थे चन्दनं समर्पयामि। त्वाङ्गन्धर्वा अगणौ स्वामिन्द्रस्वां बृहस्पतिः त्वामोखधे सोमो राजाभ्युतवान्यक्ष्मा दमुच्यत विलेपनार्थे चन्दनं समर्पयामि। अक्षन्नमे मदन्तशवप्रिया अधुगत अस्तो गतसमभानमो विप्राणविष्ठया मतिजो जान्विन्द्रते हरि चन्दनस्योपरि अक्षतान् समर्पयामि। अहिरिव भोगैः वर्जेति बाहुञ्जाया हेतिं परिबाधमानः हस्तग्नो विश्वाभ्युणानि विद्वान् भूमान् भूमाग्गुसं परिपातु विश्वतः नानापरिमलसौभाग्यद्रव्याणि समर्पयामि। ओखधिः प्रतिमोदध्वं पुष्पवतीः प्रसूवरीः अश्वा इव सजितवरिर्विरुदः पारैष्णवः नानाविधपत्रपुष्पं समर्पयामि। सायंकाले उपहारनैवेद्यं निवेदयामि।